विश्वेशं माधवं ढुण्ढिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गां भवानीं मणिकर्णिकाम्। उत्तिष्ठ काशी भगवान् प्रभु विश्वनाथो गङ्गोर्मि सङ्गति शुभैः परिभूषितोऽब्जैः श्रीढुण्ढिभैरवमुखैः सहितान्नपूर्णा माता च वाञ्छति मुदा तव सुप्रभातम्। ब्रह्मा मुरारीस्त्रिपुरान्तकारिः भानुशशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः कुर्वन्तु सर्वे भुवि सुप्रभातम्। वाराणसी स्थित गजानन ढुण्ढिराज तापत्रयापहरणे प्रथित प्रभाव आनन्दकन्दलकुलप्रसवैकभूमे नित्यं समस्त जगतः कुरु सुप्रभातम्। ब्रह्मद्रवोपमित गाङ्गपयः प्रवाहैः पुण्यैः सदैव परिचुम्बित पादपद्मे मध्येऽखिलामरगणैः परिसेव्यमाने श्रीकाशिके कुरु सदा भुवि सुप्रभातम्। प्रत्रैरसङ्ख्यमठमन्दिरतीर्थकुण्ड प्रासादघट्टनिवहैर्विदुषां वरैश्च आवर्जयस्यखिल विश्वमनांसि नित्यम् श्रीकाशिके कुरु सदा भुवि सुप्रभातम्। केवानरानुसुधियः कुधियो धियो वा वाञ्छन्ति नान्तसमये शरणं भवत्याः। हे कोटिकोटिजनमुक्तिविधानदक्षे श्रीकाशिके कुरु सदा भुवि सुप्रभातम्। या देवैरसुरैर्मुनीन्द्रतनयैर्गन्धर्वयक्षोरगैः नागैर्भूतलवासिभिर्द्वि।